कली प्रपंचरणे भूमि के भारतवर्षे भारतखंडे जम्बूद्वीपे के दंडकारण्ये महाराष्ट्र देशे मुंबई क्षेत्र में साकार नगर स्थित है। आद्यजने नाम संवत्सरे श्री सूर्यः दक्षिणायने वर्षाऋतुमासे आषाढमासे आद्यजने पूर्णमासे कम योगे आद्यजनामस्ति पूर्णपूजनस्य वहं करिष्ये देवाभ्यभाषत युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राश्नोवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषस्तततोत्थितः तमेव चार्चं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं यद्भक्त्या पुण्डरीकाक्षं सवैर्वच्चैर्नरः सदा परमं यो महत्तेजः परमं यो महत्तपः यः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम् यानि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्ठुप् तथा देवो भगवान् देवकीसुतः अमृतांशोद्भवो बीजं शक्तिर्देवकी नन्दनः स्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्ठुप्-छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवो शार्ङ्गधन्वा गदाधर इति अस्त्रं रथाङ्गपाणिरक्षोभ्य इति नेत्रं त्रिसामा सामगः सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुः सुदर्शनः काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् क्षीरोधन्वत् प्रदेशे शुचिमणिविलसत् सैकते मौक्तिकानां